श्रीमच्छंकर आचार्य शिष्य विरचितं मोहमुद्गरः। काते कान्ता धनगतचिन्ता वातुलकिं तव नास्ति नियन्ता त्रिजगति सज्जनसङ्गतिरेका भवति भवार्णवतरणे नौका। जटिलो मुण्डीलुण्ठितकेशः काषायाम्बरबहुकृतवेषः पश्यन्नपि च न पश्यति मूढः ह्युदरनिमित्तो बहुकृतवेषः। अङ्गङ्गलितं फलितं मुण्डं दशनविहीनं जातं तुण्डं वृद्धो याति गृहीत्वा दण्डं तदपि न मुञ्चत्याशापिण्डम्। अग्रे वह्निः पृष्ठे भानुरात्रौ चुबुकसमर्पितजानुः करतलभिक्षः तरुतलवासः तदपि न मुञ्चत्याशापाशः। कुरुते गङ्गासागरगमनं व्रतिपरिपालनमथवा दानं ज्ञानविहीनः सर्वमतेन मुक्तिं न भजति जन्मशतेन। सुरमन्दिरतरुमूलनिवासः शय्याभूतलमजिनं वासः सर्वपरिग्रहभोगत्यागः कस्य सुखं न करोति विरागः। योगरतो वा भोगरतो वा सङ्गरतो वा सङ्गविहीनः यस्य ब्रह्मणि रमते चित्तं नन्दति नन्दति नन्दत्येव। भगवद्गीता किञ्चिदधीता गङ्गाजललवकणिका पीता सकृदपि येन मुरारिसमर्चा क्रियते तस्य यमोऽपि न चर्चाम्। पुनरपि जननं पुनरपि मरणं पुनरपि जननी जठरे शयनम् इह संसारे बहुदुस्तारे कृपया पारे पाहि मुरारे। रथ्या कर्पटविरचितकन्थः पुण्यविवर्जितबन्धः योगी योग नियोजितचित्तः रमते बालोन्मत्तवदेव। कस्त्वं कोऽहं कुतायातः कामे जननी को मे तातः इति परिभावितनिजसंसारः सर्वं त्यक्त्वा स्वप्नविचारः। त्वयि मयि सर्वत्रैको विष्णुः व्यर्थं कुप्यसि मय्यसहिष्णुः। भवसमचित्तः सर्वत्र त्वं वाञ्छस्य चिरात् यदि विष्णुत्वं। कामं क्रोधं लोभं मोहं त्यक्त्वात्मानं पश्यति तत्त्वम्। आत्मज्ञानविहीना मूढाः ते पच्यन्ते नरकनिरूढाः। गेयं गीतानामसहस्रं ध्येयं श्रीपति रूपमजस्रं नेयं सज्जनसङ्गम् अनिशं देयं दीनजनाय तद्वित्तम्। मूढः कश्चन वैयाकरणो डुक्रेकरणाध्ययनधुरीणः श्रीमच्छंकर भगवच्छिच्यैर्बोधित आसीच्छोदितकरणः।